ऋणमोचन नरसिंह स्तोत्रम् ध्यानम् वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्तास्ते हृदये संवित् तं नृसिंहमहं भजे देवता कार्य सिद्ध्यर्थं सभास्तम्भसमुद्भवं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिंगित वामांगं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये आंत्रमालाधरं शंख चक्राब्जायुधधारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुज विषनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरगृहेः पीडितानां भक्तानां भयप्रदं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचन संगीतं अनृणे जायते सत्यो धनं शीघ्रमवाप्नुयात् ध्यानं वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्तास्ते हृदये संवित् तं नृसिंहमहं भजे देवता कार्य सिद्ध्यर्थं सभास्तम्भसमुद्भवं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिंगित वामांगं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये आंत्रमालाधरं शंख चक्राब्जायुधधारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुज विषनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरगृहेः पीडितानां भक्तानां भयप्रदं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचन संगीतं अनृणे जायते सत्यो धनं शीघ्रमवाप्नुयात् ध्यानं वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्तास्ते हृदये संवित् तं नृसिंहमहं भजे देवता कार्य सिद्ध्यर्थं सभास्तम्भसमुद्भवं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिंगित वामांगं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये आंत्रमालाधरं शंख चक्राब्जायुधधारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुज विषनाशनं श्री नृसिंहं महावीरं
नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरगृहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचनसंगितं अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात् ध्यानं वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्तास्ते हृदये संवित् तं नृसिंहमहं भजे देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आंत्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरगृहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचनसंगितं अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात् ध्यानं वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्तास्ते हृदये संवित् तं नृसिंहमहं भजे देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आंत्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरगृहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचनसंगितं अन्ध्रिणे जायते सत्यो धनं शीघ्रमवाप्नुयात्।
ध्यानम् वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्तास्ते हृदये संवित् तं नृसिंहमहं भजे देवताकार्य सिद्ध्यर्थं सभास्तंभ समुद्भवं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिंगित वामांगं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये आंत्रमालाधरं शंख चक्राब्जायुधधारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुज विषनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरगृहेः पीडितानां भक्तानामभयप्रदं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचन संगितं अन्द्रणे जायते सत्यो धनं शीघ्रमवाप्नुयात् ध्यानं वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्तास्ते हृदये संवित् तं नृसिंहमहं भजे देवताकार्य सिद्ध्यर्थं सभास्तंभ समुद्भवं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिंगित वामांगं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये आंत्रमालाधरं शंख चक्राब्जायुधधारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुज विषनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरगृहेः पीडितानां भक्तानामभयप्रदं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचन संगितं अन्द्रणे जायते सत्यो धनं शीघ्रमवाप्नुयात् ध्यानं वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्तास्ते हृदये संवित् तं नृसिंहमहं भजे देवताकार्य सिद्ध्यर्थं सभास्तंभ समुद्भवं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिंगित वामांगं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये आंत्रमालाधरं शंख चक्राब्जायुधधारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुज विषनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये
सिंहनादेन महता दिग्दन्ति भयनाशनम् श्री नृसिंहं महावीरं नमामि ऋणमुक्तये प्रहलाद वरदं श्रीशं दैत्येश्वर विदारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरगृहेः पीडितानां भक्तानां भयप्रदं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये वेद वेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचन संगितं अन्ऋणे जायते सत्यो धनं शीघ्रमवाप्नुयात् ध्यानं वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्तास्ते हृदये संवित् तं नृसिंहमहं भजे देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये आंत्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये प्रहलाद वरदं श्रीशं दैत्येश्वर विदारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरगृहेः पीडितानां भक्तानां भयप्रदं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये वेद वेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचन संगितं अन्ऋणे जायते सत्यो धनं शीघ्रमवाप्नुयात् ध्यानं वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्तास्ते हृदये संवित् तं नृसिंहमहं भजे देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये आंत्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजविषनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ति भयनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये प्रहलाद वरदं श्रीशं दैत्येश्वर विदारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरगृहेः पीडितानां भक्तानां भयप्रदं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये वेद वेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचन संगितं अन्ऋणे जायते सत्यो धनं शीघ्रमवाप्नुयात् ध्यानं
वागेशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्तास्ते हृदये संवित् तं नृसिंहमहं भजे। देवता कार्य सिद्ध्यर्थं सभास्तंभ समुद्भवं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिंगित वामांगं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। आंत्रमालाधरं शंख चक्राब्जायुधधारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रुज विषनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। प्रहलाद वरदं श्रीशं दैत्येश्वर विदारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरगृहेः पीडितानां भक्तानां भयप्रदं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचन संगितं अनृणे जायते सत्यो धनं शीघ्रमवाप्नुयात्।